भगते भगवते विश्वाश्रयाय त्वयि भक्तिनुग्रह ध्यायेऽहं रत्नवेदे शिवकलपरितो सर्वदे श्यामलङ्गे निस्तये गान्धे सरोजे शशिकलधरा वल्लके वादयन्ते कल्हारा बद्धमाला नियमितविलसा चल्लिता रक्तवस्त्रा मातङ्गीं शङ्खपात्रे मधुरे मधुमधा चित्रकोटभासिमाला जातवेद मुरारिगणो सुवर्णवन्नमगणो दादारः विश्वतो मुखः ईशेर्योर्यत्पावायवस्थः देवो वः सविता प्रार्पयतो श्रेष्ठतमाय कर्मणे अग्नो सन्नो वेदेरभिष्णयो आपो भवन्तो वेदये सञ्जोरमे श्रवन्पुनः हिरण्यगर्भाः समवर्तदाग्रे भूतस्य जातः भ्रमाभ्यां भूयात् ॐ नमो नमिकाभ्यां ॐ कृषिकाभ्यां भूयात् अग्नये नमः पुष्टाभ्यामुस्त्राय पद्भ्यानो इष्टां जगतिं सृष्टिका भेदपरिचये दीर्घे दुर्भेदार्जन्तं तदाभो हेमागर्भप्रशस्तौ त्रिनेत्रौ ध्यायेत वन्दे मध्यमौळे जनाभे ॐ स्नानरकातवेद या भवयुगाख्य सर्वकर्माणि साधय सप्तहस्तं त्रिमगन्तो शृङ्गरत्नो विशीर्षो रवताभ्यस्तं विनाशं कुशगतमरुणो बाहुस्तैश्चतुर्भिः दक्षे सत्ये श्रुवन्ता सर्वविकलशो तोमरामृतालवृत्तो सर्वेः च मात्रं च वामे कथनमविरतौ चन्द्रे सप्तजिह्वा ॐ पार्वत्याय नमः सचन्दनमन्त्रपुष्पाञ्जलिं समर्पयामि ॐ अग्निर्निरोधो ब्रह्मासनो ॐ ब्रह्मण ब्रह्मवत्ससे जायतामारस्मेराजन्यः षोडशदेव्या देवः रथोचालितागो ॐ ब्रह्मणे नमः गन्धं नमः पुष्पाणि पूजय उदये पुरितापूजने वरुणाय नमः गन्धं नमः पुष्पाणि पूजय ॐ एषो देव परिशोषत्ता पूर्वोः जातः सगर्भयन्ता स एव जातः सविश्वमानो प्रत्यं प्रजनां तिष्ठति सर्वतो तदभिक्षकानुभवतिपाद्य प्रजापते प्रसाध्याय ॐ प्रजापतये स्वाहा प्रजापतये पूर्वाधार ॐ इंद्राय स्वाहा इंद्राय उत्तराधार ॐ अग्नये स्वाहा ॐ सोमाय स्वाहा
संकल्प्य ओम भूः स्वाहा ओम भुवः स्वाहा ओम स्वः स्वाहा ओम भूर्भुवः स्वः स्वाहा ओम तन्मोऽग्निः प्रायश्चित्तहोमकरम् अचित्रमस्तु शिवं भवतु शिवं भवतु शिवं भवतु ततः पुण्याः वाचनम् चरणधरतु ओम पुण्याः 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 एवमस्तु विद्यापदामुच्चतां गोब्राह्मणभ्यः शिवं भवतु राज्ञः प्रदानाम् ओम सिद्धि ओम पुण्याः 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 एवमस्तु विद्यापदामुच्चतां गोब्राह्मणभ्यः शिवं भवतु राज्ञः प्रदानाम् श्याम्रे भवतु एवमस्तु प्रथमराज ओषिकपुत्रः श्रीमान् सुप्रददेव सर्वणः जातमुक्तो मुक्तः नागेशपुत्रः श्रीमान् रञ्जनदासो हमुनश्च धर्मपत्नी श्रीमती सवितादासीः पुनः प्रगतप्रदेन सिद्धिप्रदो गामदमो ओम गणपतये नमः ध्यानपुष्पं समर्पयामि ओम गणानां त्वां गणपतिं हवामहे प्रियाणां त्वां प्रियपतिं हवामहे निधिनां त्वां धिपतिं हवामहे वसो नमः ओम गणानां त्वां गणपतिं हवामहे प्रियाणां त्वां प्रियपतिं हवामहे निधिनां त्वां धिपतिं हवामहे वसो नमः उमाश्रुतं शोक विलासकारणो नमः विघ्नेश्वर पादपङ्कजो ओम विघ्नेश्वराय नमः अनेन हवनेन प्रियता ओम पुरुषसुतस्य साध्यनारायणः पुरुषानुष्टुप्सन्ताः जगदवेदम् उपपुरुषब्देः पुरुषो देवता नारायणस्वरूपये पुरुषसुक्तेन होमे विनियोगः ततः ध्यानः देवः सदा समत्रमण्डलमध्यमग्रहे नारायण सरसिदासनधन्यविष्टा केवलमानमकरमण्डलमहारिविरटे हारे हिरण्मयातमोद्धृतसङ्घदग्रः ओम सहस्रशीर्षा पुरुषः सहस्रार्यः सहस्रवान् सभोमे पुंसर्पदः सर्वा अत्यतिष्ठदिवसाग्नो ओम पुरुषो विदग्धं सर्वमजितभूतमुदग्धभाग्यो उदामोदग्धशेषानो जगन्तेनाखिलो भवे ओम एतावानस्य महिमातो जायामुस्य पुरुषः विश्वभूतानि त्रिपादस्यामृतं दिवे ओम विभातुर्भनुरेति पुरुषः पादोऽस्मिहा भवद्गणः ततो विश्वकलत्रमत्सा समानो समेयभे ओम ततो विराजराजतो विराजोऽधिपुरुषः सजातोऽत्यनिच्यता पश्चाद्भोजितो पुरः तदेव सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते ओम शरणां तवदिनाथ परित्राणपरायणे सर्वशान्तिहरे देवी नारायणी नमस्तुते ओम नमः महारुद्रै शिवाय सततं नमः
नमः प्रचोदये भद्राय नियताः प्रमदाः स्मदाः ओम जय कुंडे विचामुंडे जय भद्राध्यारिणी जय सर्वगते देवी कालरात्रि नमस्तुते ओम सर्वस्वरूप सर्वेश सर्वशक्ति समन्विते भयेभ्यस्त्राहि देवी दुर्गे देवी नमस्तुते इंद्रियाणां अधिष्ठात्री भूतानां च गणेशदा भूतेषु सर्वं तस्मै व्याप्तिदग्गे नमो नमः योगानुशेषातमहंसविष्टाविष्टात्मकामान् सकलातविष्टाः सदाचित्ताः ओम श्री स्वयं सुकृतीनां भुवनेश्वरलक्ष्मी पापात्मनां कृतधिया हृदयेशबुद्धि श्रद्धां श्रद्धां प्रवचना प्रभवश्चरत्या तां त्वं ददास्म परिपालयते विश्वमाय पूर्वमभीषसंश्रया तथा सुमित्रेणो दिनेषु सेविता करोनुसाद सुमहेन्द्रेश्वरी शुभानि भद्राणि विहट्टरूपात्मरूपात्मं सर्वात्मशोभितां रौद्रात्मं देवी नारायणे नमस्तुते ओम सर्वबाधाविमुक्ता धनधान्यसुधान्विता मनुष्यामलप्रसादेन भवे समेन संशयाः ओम